संस्कृत भाषाम आत्मसात कृत्यौ दैनंदिन जीवनांगत्वेन अस्याः स्वीकर्ता संस्कृत संभाषण समर्हः संस्कृतानुरागीभिः अनायासमेव संयोजनशील जनेषु एतेषु भारतादपि सुदूरम् एकोद्भूतः उत्साह संचारः दृश्यते। उत्साहस्य संचारोऽयं वसुधैव कुटुम्बकम् इति भावनां प्रकाशयति। नैतदासीत् किमपि साधारणं मेलकं साधारणी वा प्रदर्शनी दृश्यमिदमासीत् नवदिल्ल्यां छतरपुर मन्दिरस्य भव्य प्रांगण परिसरे संस्कृत भारत्या समायोजितस्य विश्व संस्कृत सम्मेलनस्य। देशस्य नाना दिग्विभागेभ्यः विश्वस्य च 17 देशेभ्यः समागताः प्रायः 5,000 संस्कृतानुरागिणः अत्र समवेताः आसन्। एभिश्च सर्वैः संस्कृतं निज दैनन्दिन व्यवहार भाषात्वेन अभिस्वीकृतमस्ति। सम्भाषणस्य तु उत्तमः महोदयः शिक्षकः प्रायः उत्तमं सम्भाषणम् अथवा उत्तमः महोदयः देशे महोदयेन सह मिलितवन्तः सर्वे अहं पृच्छामि उत्तमः महोदयः अथवा उत्तमं सम्भाषणम् मित्राणां साधारण सम्भाषणमस्तु उतवा वार्तालापः अथवा दूरभाषद्वारा स्वजनैः सह संवादः सर्वत्र हि संस्कृतस्यैव प्रयोगः समवलोकितः। अत्र हि वैदेशिकाश्चापि भारतीयैः मित्रैः साकं संस्कृतेन एव धाराप्रवाही संवाद तत्पराः सन्दृष्टाः। संस्कृतभाषायाः कथम् उपयोगं करोति? नैतदेव अत्रत्येषु विविधेषु प्रदर्शनमण्डपेषु अपि संस्कृतस्य दिव्यपरम्परा परिलक्ष्यते। प्रसारभारत्याः प्रदर्शनमण्डपे वार्तावलीत्याख्यः डीडी न्यूज वाहिन्याः संस्कृतकार्यक्रमः प्रदर्श्यते स्म। तत्रैव आकाशवाण्या प्रस्तुतस्य वाल्मीकिरामायणस्य गानमपि प्रस्तूयते स्म। अत्र हि संस्कृतसेवानिरतानां विभिन्न संस्थानां प्रदर्शनमण्डपाः अपि अवर्तन्त। एकस्मिन् मण्डपे आचार्य चाणकस्य अर्थशास्त्रस्य अंशाः सचित्रं दर्शिताः आसन्। अपरस्मिन् च दर्शनमण्डपे विभिन्न जीवजन्तूनां संस्कृतनामानि दर्शितानि आसन्। सममेव दैनिकजीवनोपयोगिवस्तूनामपि संस्कृतनामानि अत्यन्त रोचकरीत्या दर्शितानि। हमें पता नहीं था यहाँ पर इतनी सारी चीज़ें देखने को मिल जाएंगी। हम सरप्राइज कि ये सारी चीज़ें भी हैं, क्योंकि आज के टाइम में हम इन सब चीज़ों से बहुत दूर हैं, तो आज देख के बहुत अच्छा लगता है। ऐसा मेला पहली बार देखने को मिला है, बहुत अच्छा लग रहा है। यहाँ पे आके ऐसी ऐसी बहुत सारी चीज़ें हैं जो मैंने पहले कभी नहीं देखी थी। तत्र हि महिलानां पुरुषाणां च परिधानानां संस्कृतनामानि अपि मनोरमशैल्यां प्रदर्शितानि। अत्र महिलावस्त्राणां प्रदर्शनी स्थापिता अस्ति। तत्र संस्कृते वस्त्राणां किं किं नाम अस्ति तानि नामानि अत्र प्रदत्तानि सन्ति। वस्त्रसहितं यथा निचोलः, ये शाटिका, कञ्चुकं, निचोलः वर्णयुक्तः अस्ति, एषः सामान्यः अस्ति। नाक्तिकं रात्रौ धर्तुं, नक्तं यानि रात्रिः भवति, नाक्तिकं यानि रात्रिकाले यत् वस्त्रं धरति तदस्ति। स्यूतवरः, महिलापदंसुकं, उत्तरीयं, चोलः, चण्डातकं, मूर्धन्योत्तर्यं, दोपट्टम्, अर्धनिचोलः। एवं प्रकारेण अपरस्मिन् भागे पुरुषवस्त्राणां प्रदर्शनी स्थापिता अस्ति। पुरुषवस्त्रेषु दावारकं कोट् इत्यस्य कृते शब्दः अस्ति, युतकं, टीयुतकं, करांसुकं, पादांसुकं, भौतवस्त्रम्। दृश्याङ्कनं विधाय सामाजिकसञ्चारसञ्जालेषु तत्सम्प्रेषणं हि अद्यतनयुवजनानां प्रियखेलः संवृत्तः। किन्तु अत्र केचन युवानः संस्कृते स्वीय सेल्फी दृश्याङ्कनं स्वीकुर्वन्तः दरीदृश्यन्ते स्म। प्राचीनभाषा, क्लिष्टभाषा, वर्गविशेषभाषा, धर्मविशेषभाषा चेत्युदीर्य समाजे नगण्या इव सञ्जायमाना संस्कृतभाषा अद्य वैज्ञानिकानुसन्धानकारणेन निजलोकप्रियतावशाच्च विश्वमञ्चे भारतं विशिष्टरूपेण प्रतिष्ठापयति। भारतस्य गौरवं, संस्कृतेः आत्मा, संस्काराणां जननी संस्कृतभाषा अद्य युवजनानां कण्ठश्रीवर्धनपूर्वकं बुद्धिवैभवविशालतामपि द्योतयति।